शुक्राचार्य कृतं ॐ स्मरामि देवदेवेश वक्रतुण्डं महाबलम् षडक्षरं कृपा नमामि न महा एकाक्षरम् एकदन्तम् एकब्रह्म सनातनम् एकमेवाद्वितीयं च शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवम् न मामि रक्ताम्बरं रक्तवर्णम् रक्तगन्धा लेपनं रक्तपुष्पैः पूज्यमानम् नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णम् कृष्णगन्धा कृष्णपुष्पैः पूज्यमानम् नमामि रुणमुक्तये पीताम्बरं पीतवर्णम् पीतगन्धानुलेपनम् पीतपुष्पैः पूज्यमानम् नमा पुष्पैः पूज्यमानम् नमामिणमूर्तये धूम्राम्बरं दूम्रवर्णं धूम्रगन्धानुलेपनम् दूम्रपुष्पैहि पूज्यमानम् ृणमुक्तये सर्वाबरं सर्ववर्णम् सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानम् नमः जातं स्वरूपं च पाशाङ्कुशधरं शुभं सर्वविघ्नहरं देवम् न मामि रुणमुक्तये यः पटे षण्मासाभ्यान्तरे चैव तृणच्छेदो भविष्यति